पाण्डित्यं परमेश्वरी स्तुतिविधौ नैवाश्रयन्ते गिरां वैरिञ्चान्यपि गुम्फनानि विगलत् गर्वाणि शर्वाणि ते स्तोतुं त्वां परिभुल्लनीलनलिन श्यामाक्षि कामाक्षि मां वाचालीकुरुते तथापि नितरां त्वत्पादसेवादरः तापिञ्छस्तबकत्विषे तनुभृतां दारिद्र्यमुद्राद्विषे संसाराख्यतमोमुषे पुररिपोः वामाङ्कसीमाजुषे कम्पातीरम् उपेयुषे कवयतां जिह्वाकुटीं जग्मुषे विश्वत्राणपुषे नमोऽस्तु सततं तस्मै परज्योतिषे ये सन्ध्यारुणयन्ति शङ्करजटा कान्तारचन्द्रार्भकं सिन्दूरन्ति च ये पुरन्दरवधू सीमन्तसीमान्तरे पुण्यं ये परिपक्वयन्ति भजतां काञ्चीपुरे माममी पायासुः परमेश्वरप्रणयिनी पादोद्भवाः पांसवः कामाडम्बरपूरया शशिरुचा कम्रस्मितानां त्विषा कामारेरनुरागसिन्धुमधिकं कल्लोलितं तन्वती कामाक्षीति समस्तसज्जननुता कल्याणदात्री नृणां कारुण्याकुलमानसा भगवती कम्पातटे जृम्भते कामाक्षीणपराक्रमप्रकटनं सम्भावयन्ती दृशा श्यामाक्षीरसहोदरस्मितरुचिप्रक्षालिता शान्तरा वामाक्षी जनमौलिभूषणमणिः वाचां परा देवता कामाक्षीति विभाति कापि करुणा कम्पातटिन्यास्तटे श्यामा काचन चन्द्रिका त्रिभुवने पुण्यात्मनाम् आनने सीमाशून्यकवित्ववर्षजननी या कापि कादम्बिनी मारारातिमनोविमोहनविधौ काचित्तमः कन्दली कामाक्ष्याः करुणाकटाक्षलहरी कामाय मे कल्पतां प्रौढध्वान्तकदम्बके कुमुदिनी पुण्याङ्कुरं दर्शयन् ज्योत्स्नासङ्गमनेऽपि कोकमिथुनं मिश्रं समुद्भावयन् काळिन्दीलहरी दशां प्रकटयन् कम्रां नभस्यद्भुतां कश्चिन्नेत्रमहोत्सवो विजयते काञ्चीपुरे शूलिनः तन्त्राहीनतमालनीलसुषमैः तारुण्यलीलागृहैः तारानाथकिशोरलाञ्छितकचैः ताम्रारविन्देक्षणैः मातः संश्रयतां मनोमनसिज प्रागल्भ्यनाडिं धमैः कम्पातीरचरैर्घनस्तनभरैः पुण्याङ्कुरैः शाङ्करैः नित्यं निश्चलताम् उपेत्यमरुतां रक्षाविधिं पुष्णति तेजः संचयपाटवेन किरणान् उष्णद्युतेर्मुष्णति काञ्चीमध्यगताभिदीप्तिजननी विश्वान्तरे जृम्भते काचिच्चित्रमहो स्मृतापि तमसां निर्वापिका दीपिका कान्तैः केशरुचां चयैर्भ्रमरितं मन्दस्मितैः पुष्पितं कान्त्या पल्लवितं पदाम्बुरुहयोः नेत्रत्विषा पत्रितं कम्पातीरवनान्तरं विदधति कल्याणजन्मस्थली काञ्चीमध्यमहामणिर्विजयते काचित्कृपाकन्दली राकाचन्द्रसमानकान्तिवदना नागाधिराजस्तुता मूकानामपि कुर्वती सुरधुनी नीकाशवाग्वैभवम् श्रीकाञ्चीनगरी विहाररसिका शोकापहन्त्री सताम् एका पुण्यपरम्परा पशुपतेः आकारिणी राजते जाता शीतलशैलतः सुकृतिनां
दृश्या परं देहिनां लोकानां क्षणमात्रसंस्मरणतः सन्तापविच्छेदिनी आश्चर्यं बहुखेलनं वितनुते नैश्चल्यमाबिभ्रती कम्पायास्तटसीं निकापि तटिनी कारुण्यपाथो मयि ऐक्यं येन विरच्यते हरतनौ दम्भावपुम्भाविके रेखायत्कचसीं निशेखरदशां नैशाकरी गाहते औन्नत्यं मुहुरेति येन समहान् मेनासखः सानुमान् कम्पातीरविहारिणा सशरणाः तेनैव धाम्ना वयम् अक्ष्णोश्च स्तनयोः श्रिया श्रवणयोः बाहोश्च मूलं स्पृशन् उत्तंसेन मुखेन च प्रतिदिनं द्रुह्यन् पयोजन्मने माधुर्येण गिरां गतेन मृदुना हंसाङ्गनां ह्रेपयन् काञ्चीसीम्नि चकास्ति कोऽपि कविता सन्तानबीजाङ्कुरः घण्टं चान्द्रमसंवतं समनिशं काञ्चीपुरे खेलनं कालायश्च वितस्करीं तनुरुचिं कर्णे जपे लोचने तारुण्योष्मनखं पचं स्तनभरं जङ्घास्पृशं कुन्तलं भाग्यं देशिकसञ्चितं मम कदा सम्पादयेदम्बिके तन्वानं निजकेलिसौधसरणिं नैसर्गिकीणां गिरां केदारं कविमल्लसूक्तिलहरी सस्यश्रियां शाश्वतम् अंहो वञ्चनचुञ्चु किञ्चन भजे काञ्चीपुरीमण्डनं पर्यायच्छविपाकशासनमणेः पौष्पेशवं पौरुषम् आलोके मुखपङ्कजे च दधति सौधाकरीं चातुरीं चूडालं क्रियमाणपङ्कजवनी वैरागमप्रक्रिया मुग्धस्मेरमुखी घनस्तनतटी मूर्च्छालमध्याञ्चिता काञ्चीसीमनि कामिनी विजयते काचिज्जगन्मोहिनी यस्मिन्नम्बभवत्कटाक्षरजनीं मन्देऽपि मन्दस्मितज्योत्स्ना संस्नपिता भवत्यभिमुखी तं प्रत्यहो देहिनं द्राक्षामाक्षिकमाधुरी मदभर व्रीटाकरी वैखरी कामाक्षी स्वयमादनोत्यभिश्रुतिं वामे क्षणे वक्षणं काळिन्दी जलकान्तयः स्मितरुचि स्वर्वाहिनी पाथसी प्रौढध्वान्तरुजः स्फुटाधरमहो लौहित्यसन्ध्योदये माणिक्योपलकुण्टलांशुशिखिनी व्यामिश्रधूमश्रियः कल्याणैकभुवः कटाक्षसुषमाः कामाक्षि राजन्ति ते कलकलरणत्काञ्ची काञ्चीविभूषणमालिका कचभरलसच्चन्द्रा चन्द्रावतंससधर्मिणी कविकुलगिरः श्रावं श्रावं मिलत्पुलकाङ्कुरा विरचितशिरः कम्पा कम्पातटे परिशोभते सरसवचसां वीची नीची भवन्मधुमाधुरी भरितभुवना कीर्तिः मूर्तिः मनोभवजित्वरी जननि मनसो योग्यं भोग्यं नृणां तव जायते कथमिव विना काञ्चीभूषे कटाक्षतरङ्गितं भ्रमरितसरित्कूले नीलोत्पलप्रभयाभया नतजनतमः कण्ठी तुण्डीरसीं निविजृम्भते अचलतपसाम् एकः पाकः प्रसूनशरासन प्रतिभटमनोहारी नारीकुलैकशिखामणिः मथुरवचसोः मन्दस्मेरा मदङ्गजगामिनः तरुणिमजुषस्तापिञ्छाभाः तमः परिपन्थिनः कुचभरनताः कुर्युर्भद्रं कुरङ्गविलोचनाः कलितकरुणाः काञ्चीभाजः कपालिमहोत्सवाः कमलसुषमा कक्ष्यारोहे विचक्षणवीक्षणाः कुमुदसुकृतक्रीडाचूडालकुन्तलबन्धुराः
रुचिररुचिभिः तापिञ्च श्रीप्रपञ्चनचुञ्चवः पुरविजयिनः कम्पातीरे स्फुरन्ति मनोरथाः कलितरतयः काञ्चीलीला विधौ कविमण्डली वचनलहरी वासन्तीनां वसन्तविभूतयः कुशलविधये भूयासुर्मे कुरङ्गविलोचनाः कुसुमविशिखारातेः अक्ष्णां कुतूहलविभ्रमाः कबलिततमस्काण्ठाः तुण्डीरमण्डलमण्डनाः सरसिजवनी सन्तानानाम् अरुन्तुतशेखराः नयनसरणेः नेदीयांसः कदानुभवन्ति मे तरुणजलदश्यामाः शम्भोस्तभः फलविभ्रमाः अचरममिषुं दीनं मीनध्वजस्य मुखश्रिया सरसिजभुवो यानं म्लानं गतेन च मञ्जुना त्रिदशसदसाम् अन्नं खिन्नं गिरा च वितन्वती तिलकयति सा कम्पातीरं त्रिलोचनसुन्दरी जननि भुवने चङ्क्रम्येऽहं कियन्तमनेहसं कुपुरुषकरभ्रष्टैः दुष्टैः धनैः उदरं भरिः तरुणकरुणे तन्त्राशून्ये तरङ्गयलोचने नमति ते किं चेत् काञ्चीपुरी मणिदीपिके मुनिजनमनः पेटीरत्नं स्फुरत्करुणानटी विहरणकला गेहं काञ्चीपुरी मणिभूषणं जगति महतो मोहव्यातेः नृणां परमौषधं पुरहरदृशां साफल्यं मे पुरः परिजृम्भतां मुनिजनमनो धाम्ने धाम्ने वचोमय जाह्नवी हिमगिरितटप्राग्भाराय अक्षराय परात्मने विहरणजुषे काञ्चीदेशे महेश्वरलोचन तृतयसरसक्रीडा सौदाङ्गणाय नमो नमः मरकतरुचां प्रत्यादेशं महेश्वरचक्षुषाम् अमृतलहरी पूरं पारं भवाक्यपयोनितेः सुचरितफलं काञ्चीभाजो जनस्य पचेलिमं हिमशिखरिणो वंशस्यैकं वतंसमुपास्महे प्रणमनदिनारम्भे कम्पानदी सखितावके सरसकवितोन्मेषः पूषा सतां समुदञ्चितः प्रतिभटमहाप्रौढप्रोद्यत्कवित्वकुमुद्वती नयति तरसा निद्रामुद्रां नगेश्वरकन्यके शमितजडिमारम्भा कम्पातटीनिकटेचरी निहतदुरितस्तोमा सोमार्धमुद्रितकुन्तला फलितसुमनो वाञ्छा पाञ्चायुधी परदेवता सफलयतु मे नेत्रे गोत्रेश्वरप्रियनन्दिनी मम तु धिषणा पीढ्या जाड्यातिरेककथं त्वया कुमुदसुषमा मैत्री पात्री वतंसितकुन्तलां जगति शमिदस्तम्भां कम्पानदीनिलयामसौ शयति हि गळत्तन्द्रा चन्द्रावतंसधर्मिणीम् परिमलपरीपाकोद्रेकं पयोमुचिकाञ्चने शिखरिणि पुनर्द्वैधीभावं शशिन्यरुणातपम् अपि च जनयन् कम्पोर्लक्ष्मीम् अनम्बुनिकोऽप्यसौ कुसुमधनुषः काञ्चीदेशे चकास्ति पराक्रमः पुरदमयितुः वामोत्सङ्गस्थले नरसज्ञया सरसकविताभाजां काञ्चीपुरोदरसीमया तटपरिसरैः निहाराद्रेः वजोभिरकृत्रिमैः किमिव न तुलाम् अस्मच्छेतो महेश्वरि गाहते नयनयुगलीम् अस्माकीनां कदानुभले ग्रहीं विदधति गतौ व्याकुर्वाणा गजेन्द्रचमत्क्रियां मरकतरुचो माहेशानाः घनस्तननमृताः सुकृतविभवाः प्राञ्चः काञ्चीवतं सदुरन्तराः मनसि जयशः पारम्पर्यं मरन्दझरीसुवां कविकुलगिरां कन्दं
कम्पात् नदीतटमण्डनं मधुरललितं मत्कं चक्षुः मनीषि मनोहरं पुरविजयिनः सर्वस्वं तत्पुरस्कुरुते कदा शिथिलिततमो लीलां नीलारविन्दविलोचनां दहनविलसत्फालां श्रीकामकोटिम् उपास्महे करधृदलसच्छूलां कालारिचित्तहरां परां मनसि च कृपालीलां लोलालकाम् अलिकेक्षणां कलालीलाशाला कविकुलवचः कैरववनी शरज्योत्स्नाधारा शशधरशिशुश्लाघ्यमुकुटी पुनीतेनः कम्पा पुलिनतटसौहार्दतरला कथाचक्षुर्मार्गं कनकगिरिधानुष्कमहिषी नमस्तानम्रेभ्यः स्तनगरिमगर्वेण गुरुणा दधानेभ्यः चूडाभरणम् अमृतस्यन्ति शिशिरं सदा वास्तव्येभ्यः सविदभुवि कम्पाख्यसरिते यशो व्यापारेभ्यः सुकृतविभवेभ्यो रतिपतेः असूयन्ती काचित् मरकतरुचो नाकिमुकुटी कदम्बं चुम्बन्ती चरणनखचन्द्रांशुपटलैः तमोमुद्रां विद्रावयतु मम काञ्चीनिलयना हरोत्सङ्गः श्रीमन् मणिगृहमहादीपकलिका अनाद्यन्ता काचित् सुजननयनानन्दजननी निरुन्धाना कान्तिं निजरुचिविलासैर्जलमुचां स्मरारे स्तारल्यं मनसि जनयन्ती स्वयमहो गलत्कम्पा शम्पा परिलसति कम्पा परिसरे सुधाडिण्डीरश्रीः स्वितरुचिषु तुण्डीरविषयं परिष्कुर्वाणासौ परिहसितनीलोत्पलरुचिः सनाभ्याम् आनम्रा स्तबगयतु मे काङ्क्षिततरुं दृशामैशानीनां सुकृतफलपाण्डित्यगरिमा कृपाधारा द्रोणी कृपणधिषणानां प्रणमतां निहन्त्री सन्तापं निगममुकुटोत्तं सकलिका पराकाञ्ची लीला परिचयवती पर्वतसुता गिरां नीवी देवी गिरिशपरतन्त्रा विजयते कवित्वश्रीकन्दः सुकृतपरिपाटी हिमगिरेः विधात्री विश्वेषां विषमशरवीरध्वजपटी सखी कम्पा नद्याः पदहसितपाथोजयुगळी पुराणी पायान्नः पुरमथनसाम्राज्यपदवी दरिद्राणां मध्ये दरदलिततापिञ्च सुषमाः स्तनाभोगक्लान्ताः तरुणहरिणाङ्गाङ्कितकचाः हराधीना नानाविबुधमुकुटीचुम्बितपदाः कदा कम्पातीरे कथय विहरामो गिरिसुते वरीवर्तुस्तेमा त्वयि मम गिरां देवि मनसः नरीनर्तु प्रौढा वदनकमले वाक्यलहरी चरीचर्तु प्रज्ञा जननि जडिमानः परजने सरीसर्तु स्वैरं जननि मयि कामाक्षि करुणा क्षणात्ते कामाक्षि भ्रमरसुषमा शिक्षणगुरुः कटाक्षव्याक्षेपो मम भवतु मोक्षाय विपतां नरीनर्तु स्वैरं वचनलहरी निर्जरपुरी सरिद्वीची नीची कर्णपटुरास्ये मम सदा पुरस्तान्मे भूयः प्रशमनपरः स्तान् मम रुजां प्रचारस्ते कम्पा तडविहृतिसम्बादिनि दृशोः इमां याज्ञाम् ऊरीकुरु सपति दूरीकुरु तमः परीपाकं मत्कं सपति बुधलोकं च नय माम् उदञ्छन्ति काञ्चीनगरनिलये त्वत्करुणया समृद्धा वाग्धाटी परिहसितमाध्वीकवयताम् उबादत्ते मारप्रतिभटजडाजूटमुकुटी कुटीरोल्लासिन्याः शतमखतटिन्या जयपटी श्रियं विद्यां दद्यात् जननि नमतां कीर्तिममितां सुपुत्रान् प्रादत्ते तव झटिति कामाक्षि करुणा
त्रिलोक्याम् आधिक्यं त्रिपुरपरिपन्थिप्रणयिनी प्रणामस्त्वत्पादे शमितदुरिते किं न कुरुते मनस्तम्भं स्तम्भं गमयदुपकम्पं प्रणमतां सदालोलं नीलं चिकुरजितलोलम्बनिकरं गिरां दूरं स्मेरं धृतशशिकिशोरं पशुपतेः दृशां योग्यं भोग्यं तुहिनगिरिभाग्यं विजयते घनश्यामान् कामान्तकमहिषि कामाक्षि मथुरान् दृशां पातान् एतान् अमृतजलशीतान् अनुपमान् भवोत्पाते भीते मयि वितरनाथे दृढभवन् मनःशोके मूके हिमगिरिपताके करुणया नतानां मन्दानां भवनिगळबन्धाकुलधियां महान्त्यं रुन्धानाम् अभिलषितसन्तानलतिकां चरन्तीं कम्पायाः तडभुवि सवित्रीं त्रिजगतां स्मरामस्तां नित्यं स्मरमथनजीवातु कलिकां पराविद्या हृद्याश्रितमदनविद्यामरकतप्रभा लीला परवशितशूलायुधमनाः तमः पूरं दूरं चरणनतपौरन्दरपुरी मृगाक्षी कामाक्षी कमलतरलाक्षी नयतु मे अहन्नाख्यामत्कं कबलयति हाहन्तहरिणी हठात् संविद् रूपं हरमहिषि सस्याङ्कुरमसौ कटाक्षव्याक्षेपप्रकटहरिपाषाणपटलैः इमामुच्चैः उच्चाटय झटिति कामाक्षि कृपया बुधे वा मूके वा तव पतति यस्मिन् क्षणमसौ कटाक्षः कामाक्षि प्रकटजडिमक्षोदपडिमा कथं कारं नास्मै करमुकुलचूडालमुकुटा नमो वाकं ब्रूयुः नमुचि परिबन्धिप्रभृतयः प्रतीचीं पश्यामः प्रकटरुचिनीवारकमणि प्रभासद्रीचीनां प्रदलितषडाधारकमलां चरन्तीं सौषुम्ने पथिपरपदेन्दुप्रविगळत् सुधाद्रां कामाक्षीं परिणतपरं ज्योतिरुदयां जम्भाराति प्रभृतिमुकुटीः पादयोः पीटयन्ती गुम्फान् वाचां कविजनकृतान् स्वैरम् आरामयन्ती शम्पालक्ष्मीं मणिगणरुचा पाडलैः प्रापयन्ती कम्पातीरे कविपरिषदां जृम्भते भाग्यसीमां चन्द्रापीडां चतुरवदनां चञ्चलापाङ्गलीलां कुन्दस्मेरां कुचभरनतां कुन्दलोद्धूतभृङ्गां मारारातेः मतनशिखिनं मांसलं दीपयन्तीं कामाक्षीं तां कविकुलगिरां कल्पवल्लीम् उपासे कालाम्भोतप्रकरसुषमां कान्तिभिस्तर्जयन्ती कल्याणानाम् उदयसरणिः कल्पवल्ली कवीनां कन्दर्पारेः प्रियसहचरी कल्मषाणां निहन्त्री काञ्चीदेशं तिलकयति सा कापि कारुण्यसीमा ऊरीकुर्वन् उरसिजतटे चातुरीं भूधराणां पाथोजानां नयनयुगळे पारिपन्थ्यं वितन्वन् कम्पातीरे विहरति रुचा मोखयन्मेघशैलीं कोकद्वेषं शिरसि कलयन् कोऽपि विद्याविशेषः काञ्चीलीला परिचयवती कापि तापिञ्छलक्ष्मीः जाड्यारण्ये हुतवहशिका जन्मभूमिः कृपायाः माकन्दश्रीः मथुरकविता चातुरी कोकिलानां मार्गे भूयान् मम नयनयोः मान्वधी कापि विद्या सेतुर्मातः मरकतमयो भक्तिभाजाम्भवाब्धौ लीलालोला कुवलयमयी मान्वधी वैजयन्ती काञ्चीभूषा पशुपतिदृशां कापि कालाञ्जनाळी मत्कं दुःखं शिथिलयतु ते मञ्जुळापाङ्गमाला व्यावृण्वानाः कुवलयदलप्रक्रिया वैरमुद्रां व्याकुर्वाणा मनसिज महाराज साम्राज्यलक्ष्मीं काञ्चीलीला विहृतिरसिके
काङ्क्षितं नः क्रियासुः बन्धच्छेदे तव नियमिनां बद्धदीक्षाः कटाक्षाः कालाम्भोदे सितरुचिदलं कैतकं दर्शयन्ति मध्ये सौदामिनि मधुलिहां मालिकां राजयन्ति हंसारावं विकचकमले मञ्जुमुल्लासयन्ति कम्पातीरे विलसति नवा कापि कारुण्यलक्ष्मीः चित्रं चित्रं निजमृतुतया भर्त्सयन् पल्लवालीं पुंसां कामान् भुवि च नियतं पूरयन् पुण्यभाजां जातः शैलान्न तु जलनितेः स्वैरसञ्चारशीलः काञ्चीभूषा कलयतु शिवं कोऽपि चिन्तामणिर्मे ताम्राम्भोजं जलदनिकटे तत्र बन्धूकपुष्पं तस्मिन्मल्लीकुसुमसुषमां तत्र वीणानिनादं व्यावृण्वाना सुकृतलहरी कापि काञ्चीनगर्याम् ऐशानी सा कलयति तराम् ऐन्द्रजालं विलासम् आहारांशं त्रिदशसदसाम् आश्रये चातकानाम् आकाशोपर्यपि च कलयन् आलयं तुङ्गम् येषां कम्पातीरे विहरति तरां कामधेनुः कवीनां मन्दस्मेरो मदननिगमप्रक्रिया सम्प्रदायः आर्द्रीभूतैः अविरलकृपैः आत्तलीलाविलासैः आस्थापूर्णैः अधिकचपलैः अञ्चिताम्भोजशिल्पैः कान्तैर्लक्ष्मीललितभवनैः कान्तिकैवल्यसारैः काश्मल्यं नः कबलयतु सा कामकोटिकटाक्षैः आधून्वन्त्यै तरलनयनैः आङ्गजीं वैजयन्तीम् आनन्दिन्यै निजपदजुषाम् आत्तकाञ्चीपुरायै आस्माकीनं हृदयमखिलैः आगमानां प्रपञ्चैः आराध्यायै स्पृहयति तराम् आदिमायै जनन्यै दूरं वाचां त्रिदशसदसां दुःखसिन्धोस्तरित्रं मोहक्षेलक्षितिरुहवने क्रूरधारं कुठारं कम्पातीरप्रणयिकविभिः वर्णितोद्यच्छरित्रं शान्त्यै सेवे सकलविपदां शाङ्करं तत्कळत्रम् घण्टीकृत्य प्रकृतिकुटिलं कल्मषं प्राथिपः श्रीशुण्डीरत्वं निजपदजुषां शून्यतन्त्रं दिशन्ति तुण्डीराख्ये महति विषये स्वर्णवृष्टिप्रदात्री चण्डीदेवी कलयति रतिं चन्द्रचूडालचूडे येन ख्यातो भवति सगृही पूरुषो मेरुधन्वा यदृक्कोणे मदननिगमप्राभवम्बो भवीति यत्प्रीत्यैव त्रिजगदधिपः जृम्भते किं पचानः कम्पातीरे सजयति महान् कश्चिदोजो विशेषः धन्या धन्या गतिरिह गिरां देवि कामाक्षि यन्मे निन्द्यां भिन्द्यात् सपदि जडतां कल्मषात् उन्मिषन्ति साध्वी माध्वी रसमधुरता भञ्जिनी मञ्जुरीतिः वाणी वेणी झटिति वृणुतात् स्वर्धुनी स्पर्धिनी मां यस्या वाटी हृदयकमलं कौसुमी योगभाजां यस्याः पीठी सततशिशिरा शीकरैर्माकरन्दैः यस्याः पेटी श्रुतिपरिचलन् मौलिरत्नस्य काञ्ची सा मे सोमाभरणमहिषी साधयेत् काङ्क्षितानि एका माता सकलजगताम् ईयुषी ध्यानमुद्राम् एकां राधीश्वरचरणयोः एकताना समिन्धे ताटङ्कोद्यन्मणिगणरुचा ताम्रकर्णप्रदेशा तारुण्यश्रीस्तपकिततनुः तापसी कापि बाला दन्दादन्ति प्रकटनकरी दन्दिभिर्मन्दयानैः मन्दाराणां मदपरिणतिं मध्नति मन्दहासैः अङ्कुराभ्यां मनसि जतरोः अङ्कितोरोः कुचाभ्याम् अन्धः काञ्ची स्फुरति जगताम् आदिमा कापि माता त्रयम्बककुटुम्बिनीं त्रिपुरसुन्दरीम् इन्दिरां
पुलिन्दपतिसुन्दरीं त्रिपुरभैरवीं भारतीं मतङ्गकुलनायिकां महिषमर्दिनीं मातृकां भणन्ति विबुधोत्तमा विहृतिमेव कामाक्षि ते महामुनिमनोनटी महितरम्यकम्पातटी कुटीरकविहारिणी कुटिलबोधसंहारिणी सदा भवतु कामिनी सकलदेहिनां स्वामिनी कृपातिशयकिङ्करी मम विभूतये शाङ्करी जडाः प्रकृतिनिर्धनाः जनविलोचनारुन्तुताः नराजननिवीक्षणं क्षणमवाप्य कामाक्षि ते वचस्सु मधुमाधुरीं प्रकटयन्ति पौरन्दरी विभूतिषु विडम्बनां वपुषि मान्मतीं प्रक्रियां घनस्तनतटस्फुटस्फुरितकञ्चुली चञ्चली कृतत्रिपुरशासना सुजनशीलितोपासना दृशोः सरणिमश्नुते मम कदानु काञ्चीपुरे परापरमयोगिनां मनसि चित्कला पुष्कला कवीन्द्रहृदये चरी परिगृहीतकाञ्चीपुरी निरूढकरुणाझरी निखिललोकरक्षाकरी मनःपतदवीयसी मदनशासनप्रेयसी महागुणगरीयसी मम दृशोऽस्तु नेदीयसी धनेन न रमामहे घलजनान्न सेवामहे न चापलमयामहे भवभयान्न दूयामहे स्थिरां तनुमहेतरां मनसि किं च काञ्चीरतस्मरान्तककुटुम्बिनी चरणपल्लवोपासनां सुराः परिजनावपुर्मनसि जाय वैरायते त्रिविष्टपनितम्बिनी कुचतटी च केलीगिरिः गिरः सुरभयो वयस्तरुणिमादरिद्रस्य वा कटाक्षसरणौ क्षणं निपतितस्य कामाक्षि ते पवित्रय जगत्त्रयी विबुधबोधजीवातुपिः पुरत्रयविमर्दिनः पुलककञ्चुलीदायिभिः भवक्षयविचक्षणैः व्यसनमोक्षणैर्वीक्षणैः निरक्षरशिरोमणिं करुणयैव कामाक्षि मां कदा कलितखेलनाः करुणयैव काञ्चीपुरे कलाय मुकुलत्विषः शुभकदम्बपूर्णाङ्कुराः वयोधरभरालसाः कविजनेषु ते बन्धुराः पचेलिमकृपारसाः परिपतन्ति मार्गे दृशोः अशोध्यमचलोद्भवं हृदयनन्दनं देहिनाम् अनर्घमतिकाञ्चितत् किमपि रत्नमुद्योतते अनेन समलङ्कृता जयति शङ्कराङ्कस्थली कदास्य मम मानसं व्रजति पेटिका विभ्रमं परामृतझरी प्लुता जयति नित्यमन्तश्चरी भुवामपि बहिश्चरी परमसंविदेकात्मिका महद्भिरपरोक्षिता सततमेव काञ्चीपुरे ममान्वहमहं मतिः मनसि भातु माहेश्वरी तमो विपिनधाविनं सततमेव काञ्चीपुरे विहाररसिकापरा परमसंविदुर्वीरुहे कटाक्षनिकलैर्दृढं हृदयदुष्टदन्तावलं चिरं नयतु मामकं त्रिपुरवैरिसीमन्तिनी त्वमेव सति चण्डिका त्वमसि देवी चामुण्डिका त्वमेव परमातृका त्वमपि योगिनी रूपिणी त्वमेव किल शाम्भवी त्वमसि कामकोटिजया त्वमेव विजया त्वयि त्रिजगदम्ब किं ब्रूमहे परे जननि पार्वती प्रणतपालिनी प्रादिभप्रदात्रि परमेश्वरी त्रिजगदाश्रिते शाश्वते त्र्यम्बककुटुम्बिनी त्रिपदसङ्गिनी त्रीक्षणे त्रिशक्तिमयि वीक्षणं मयि निधेहि कामाक्षि ते मनोमधुकरोत्सवं विदधती मनीषाजुषां स्वयं प्रभववैखरी विपिनवीथिकालम्बिनी अहो शिशिरिता कृपा मधुरसेन कम्पातटे चराचरविधायिनी चलति कापि चिन्मञ्जरी कलावति कलाभृतो मुकुटसीं निलीलावती स्पृहावति महेश्वरे भुवनमोहने भास्वती
प्रभावति रमे सदा महितरूपशोभावती त्वरावति परे सतां गुरुकृपाम्बुधारावती त्वयैव जगदम्बया भुवनमण्डलं सूयते त्वयैव करुणार्द्रया तदपि रक्षणं नीयते त्वयैव खरकोपया नयनपावके हूयते त्वयैव किल नित्यया जगति सन्ततं स्थीयते चराचरजगन्मयीं सकलहृन्मयीं चिन्मयीं गुणत्रयमयीं जगत्त्रयमयीं त्रिधामामयीं परापरमयीं सदा दशदिशां निशाहर्मयीं परां सततसन्मयीं परमचिन्मयीं शीलये जय जगदम्बिके हरकुटुम्बिनी वक्त्ररुचां जितशरदम्बुजे घनविडम्बिनि केशरुचां परमवलम्बनं कुरु सदा पररूपधरे मम गतसंविदो जडिमडम्बरताण्डविनः भुवनजननि भूषा भूतचन्द्रे नमस्ते कलुषशमनिकम्पातीरगेहे नमस्ते निखिलनिगमवेद्ये नित्यरूपे नमस्ते परशिवमयि पाशच्छेदहस्ते नमस्ते क्वणत्काञ्ची काञ्चीपुरमणिविपञ्चीलयझरी शिरः कम्पा कम्पा वसतिरनुकम्पा जलनिधिः घनश्यामा श्यामा कठिनकुचसीमा मनसि मे मृगाक्षी कामाक्षी हरनटनसाक्षी विहरतात् समरविजयकोटि साधकानन्दधाटी मृदुगुणपरिपेटी मुख्यकादम्बवाटी मुनिनुतपरिपाटी मोहिता जाण्टकोटी परमशिववतूटी पातु मां कामकोटी इमं परवरप्रदं प्रकृतिपेशलं पावनं परापरचिताकृतिप्रकटनप्रदीपायितं स्तवं पठति नित्यदा मनसि भावयन् अम्बिकां जपैरलमलं मखैरधिकदेहसंशोषणैः परां मनसि भावयन् प्रतिदिनं तु भट्टारिकां पठन् स्तुतिमिमां जनः प्रचितनामपारायणः सुधाकरकलाञ्जितः सुरकदम्बसंसेवितः कलायमुकुलच्छविः भवति कामकोटिस्वयम् इति श्रीमूककविसार्वभौमकृतौ पञ्चशत्यां स्तुतिशतकं सम्पूर्णम्।